देवताय नमः। ओं समस्तः ग्रहदेवता दिग्देवताभ्यो नमः। ओं दिग्भालकरूपाय नमः। ओं महारूपे नमः। समस्त नवग्रह देवताभ्यो नमः। ओं आदित्यः सोमाय मङ्गलः च बुधाय गुरुशुक्रशनित्य च राघवे गदवे स्वाहा। ओं आदित्याय सोमाय मङ्गलाय च बुधाय गुरुशुक्रशनित्य च राघवे गदवे स्वाहा। ओं आदित्याय सोमाय मङ्गलाय च बुधाय गुरुशुक्रशनित्य च राघवे गदवे स्वाहा। ओं श्री महा समस्त रूपे नमः। बालकरूपाय नमः। श्री नवग्रह देवताभ्यो नमः। ओं सद्गुरुभ्यो नमः। ओं इदं वसमनाय स्वाहा। महामङ्गलस्वरूभ्याय नमः। ओं श्रीमहारूपे नमः। पूर्णाहुतिं कृत्वा महामङ्गलस्वरूभ्याय समस्त गुरुदेवताभ्यो नमः। श्री श्री महापुण्य महाश्री प्रणानंद स्वामी श्री आटुस्वामी नमः। ओं इदं वसमनाय स्वाहा। ओं श्री महामङ्गलस्वरूभ्याय नमः। योगुरुभाय नमः। पुण्यप्रदायाय नमः। ओं सद्गुरुभ्याय नमो नमः। ओं सद्गुरुवे नमः। ओं श्री महा रुद्रप्रियाय नमः। ओं रुद्रनामावलिप्रणं ओं नमो भगवते रुद्ररूपाय नमः। ओं नमस्ते हस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बहाय त्रिपुरान्तहाय त्रिकालाग्नि कालाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमः। सर्वमङ्गलरूपे नमः। ओं समस्तः पूर्णाहुतिं कृत्वा எல்லாருக்குமே காமிச்சிட்டு இங்கே இருந்தது.